Namami Dhanvantarimadi Devam. Thank you.
शत्रुकुलं यदि मुञ्चति मुञ्चति मामलता इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम् Quer estudar conosco? Se liga aí na descrição e manda um namastê. Om Namo Bhagavate Vasudevaya Dhanvantaraye Amrita Kalashastaya Sarvamaya Vinashanaya.